धर्म पराक्रमः भूतमव्य पवन्नाथ पवन पावनो नरः कामः कामकृत्कान्तः काम कामप्रद प्रभुः युगादिवद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रयुगनन्दयुत इष्टो विशिष्टशिष्टेश्च शिखण्डेन वृषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महेधरः अच्युतप्रतितप्राणप्राणो वासवानुजः अपान्विधिरनिष्ठानमप्रमत्तप्रतिष्ठितः सन्दःसन्दधरो धूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानो रादिदेव पुरन्दरः अशोकस्तारणस्तारशूरशौरिर्गणेश्वरः अनुकूलशतावर्तपद्मनिवेक्षणः पद्मनाभोरविन्दाक्ष पद्मगर्भशरीरवृत महर्धिरुद्धोरुद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवार्षमितिन्ययः निक्षरो रोहितो मार्गो हेतुर्नामोदरः सः महीधरो महाभागो वेगवानमिताशनः उद्भवक्षोभणो देव श्रीगर्भ परमेश्वरः करणम् कारणम् कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परब्धे परमस्पष्टस्तुष्टपुष्टशुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतांशेषो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुषप्राणप्राणदप्रणवक्रतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो